ईश्वर परम कृष्ण सच्चिदानंद विग्रह अनादिरादि गोविंद सर्व कारण कारण चिंतामणि प्रकर सद्म सुकल्प वृक्ष लक्षामृतेषु सुरभिराभिपालयन्तं लक्ष्मी सहस्र शत संभ्रम सेव्यमानं गोविन्दमादिपुरुषं तमहं भजामि वेणुं कृणन्तं अरविन्ददलाय दक्षं बर्हावतंसम् असितं बुधसुन्दराङ्गं कन्दर्पकोटिकमनीयविशेषशोभं गोविन्दमादिपुरुषं तमहं भजामि आलोल चंद्रकुल सद्वनमल्लवंशी रत्नांगदं प्रणकेलिकलाविलासं श्यामं त्रिभंगललितनियत प्रकाशं गोविन्दमादिपुरुषं तमहं भजामि अंगानि च सकलेन्द्रियप्रीतिमन्ति पश्यन्ति पान्ति कलयन्ति चिरं जगन्ति आनन्दचिन्मय सदुज्जल विग्रहस्य गोविन्दमादिपुरुषं तमहं भजामि अद्वैतमच्युतमनादिमनन्तरूपम् आद्यं पुराणपुरुष नवयौवनं च वेदेषु दुर्लभं मदुर्लभम् आत्मभक्तौ गोविन्दमादिपुरुषं तमहं भजामि पंथस्तु कोटि शतवत्सर संप्रगम्य वायुरथापि मनुषा मुनिपुङ्गवान् शापि अस्ति यत्प्रपादशिं नियविचिन्ततत्ते गोविन्दमादिपुरुषं तमहं भजामि एकोऽपि यशो रचयितो जगदण्डकोटिं यच्छक्तिरस्ति जगदण्डचयजन्तन्त अण्डन्तरस्थ परमाणुचयन्तरस्थं गोविन्दमादिपुरुषं तमहं भजामि यद्भावभाविता धियो मनुजस्तथैव सम्प्रप्यरूपो महिमा शनयानभूष शुक्तैर्यमेव निगमो प्रतितैस्तुवन्ति गोविन्दमादिपुरुषं तमहं भजामि आनंद चिन्मय रसोपतिभावितावीरेव निजरूपोतया कलाभिः गोलोको एव निवसति अखिलात्मभूत गोविन्दमादिपुरुषं तमहं भजामि प्रेमाञ्जनचरित भक्ति विलोचनेन सन्तोषदैव हृदयेषु विलोकयन्ति यं श्याम सुन्दरं चिन्तगुणस्वरूपं गोविन्दमादिपुरुषं तमहं भजामि रामादिमूर्तिषु कलानियमेन तिष्ठत् नानावतारमकुरात् भुवनेषु किन्तत् कृष्णो स्वयं स्वभावत् परमोपमं च गोविन्दमादिपुरुषं तमहं भजामि यस्य प्रभवत जगदण्डकोटि कोटिषु अशेषु वसुधा विभूतिभिन्नं तद्ब्रह्मनिष्कलमनन्तमशेषभूतं गोविन्दमादिपुरुषं तमहं भजामि मायाहिजस्य जगदण्डशतानि सूते त्रैगुण्य तद्विषय वेद पितायमान सत्तावलम्बी परसत्यं विशुद्धसत्यं गोविन्दमादिपुरुषं तमहं भजामि आनंद चिन्मय रसात्मय मनसु या प्राणिनां प्रतिफलं स्मरुताम् उपेत्ता लीला इतेन भुवनानि जयत्यजस्रं गोविन्दमादिपुरुषं तमहं भजामि गोलोकनाम्नि निजधाम्नि तले च शश्च देवी महेश हरिधामेषु तेषु तेषु ते ते प्रभाव निचया विहितश्च येन गोविन्दमादिपुरुषं तमहं भजामि सृष्टि स्थिति प्रलय साधन शक्तिरेका छायेव जस्व भुवनानि बिभर्ति दुर्गा इच्छानुरूपपि जस्व चेष्टतेषा गोविन्दमादिपुरुषं तमहं भजामि क्षीरं यथा दधि विकार विशेषयोगं सञ्जयति नहि ततो पृथगस्ति हेतु यशम्भुतमपि तथा समुपायति कार्यं गोविन्दमादिपुरुषं तमहं भजामि दीपार्चिरेव दशन्तरमभ्युपेत दीपायते बिभृतेतु समानधर्म अंतरिक्षः विष्णुतया विभाति गोविन्दमादिपुरुषं तमहं भजामि या कारणनभो जले भजति स्म योग निद्रम् अनन्तशेषयोग निद्रम् आधार शक्तिम् अवलम्ब्य परम समूर्तिं गोविन्दमादिपुरुषं तमहं भजामि यश्च प्रभा यश्चैक अथावलम्ब जीवन्तिलमो विलोज जगदण्डनाथ विष्णुर्महान् स एव यस्य कलाविशेषो गोविन्दमादिपुरुषं तमहं भजामि भास्वञ्जतस्मा सकलेषु निजेषु तेथा श्रियं कियत् प्रकटयति जगदपि तत्पदत्र ब्रह्मा एष जगदण्डविधानकर्ता गोविन्दमादिपुरुषं तमहं भजामि यत्पादपद्मयुगविनिधय कुम्भ दन्दे प्रणाम समाये शगनाधिराज विघ्नान् विहन्तु मलमश्च जगत्त्रयश्च गोविन्दमादिपुरुषं तमहं भजामि अग्निर्मयी गगनम् अम्बो मरुद्दिशाश्च कालस्ततस्मि मनसीति जगत्त्रयानि यस्मात् भवन्ति विभवन्ति
विशन्ति यं च गोविन्दमादिपुरुषं तमहं भजामि यश्चक्षुरेश सविता सकलो ग्रहाणं राजा समस्तशूरमूर्तिरशेष तेज यश्चक्रया भ्रमति संवृतकालचक्र गोविन्दमादिपुरुषं तमहं भजामि धर्मवतपापरिचय श्रुतस्तपंसि ब्रह्मादिकीतो पटोगाय दवश्च जीव तद्यत्तमत्तो विभवो प्रकटो प्रभवो गोविन्दमादिपुरुषं तमहं भजामि यस्तु इंद्रगोपम अतो इंद्र अवश्य कर्म बंध अनुरूपम फलभजनम अतनोति कर्माणि निदधाति किंतु च भक्ति भाजम गोविन्दमादि पुरुषं तमहं भजामि यं क्रोध काम सहज प्रणयादि भीति वत्सल मोह गुरुगौरवशेप्यमानं संचिन्ततस्य सदृशं तनूरेपि रेपे गोविन्दमादि पुरुषं तमहं भजामि श्रिय कांता कांतो परमो पुरुषो कल्पतरोः ध्रुमा भूमि चिन्तामणि गणमयि त्वयममृतं तथा गानं नट्टं गमनपि वंशी प्रियसखी चिदानन्दं ज्योति तदशतम अपि च सयत्र शिरब्धि श्रवति सुरभिव्याश्च सिंहान् निमेषार्थको वा प्रजति नाही तत्रपि समय भजे चेतोदीपं तमहं इह गोलोकम् इति यं विदन्तश्चे सन्तो किति विरचर कतिपये।